श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सेयं कनकवर्णांगी सेयं कनकवर्णांगी नित्यं सुस्मितभाषिणी नित्यं सुस्मितभाषिणी सेयं कनकवर्णांगी सेयं कनकवर्णांगी नित्यं सुस्मितभाषिणी नित्यं सुस्मितभाषिणी सहते यातनामेतां सहते यातनामेताम् अनर्थानामभागिनी अनर्थानामभागिनी सहते यातनामेतां सहते यातनामेताम् अनर्थानामभागिनी अनर्थानामभागिनी सेयं कनकवर्णांगी नित्यं सुस्मितभाषिणी सहते यातनामेताम् अनर्थानामभागिनी इमां तु शीलसम्पन्नां इमां तु शीलसम्पन्नां द्रष्टुमिच्छति राघवः द्रष्टुमिच्छति राघवः इमां तु शीलसम्पन्नां इमां तु शीलसम्पन्नां द्रष्टुमिच्छति राघवः द्रष्टुमिच्छति राघवः रावणेन प्रमथितां रावणेन प्रमथितां प्रपामिव पिपासितः प्रभामिव विपासितः रावणेन प्रमथितां रावणेन प्रमथितां प्रपामिव पिपासितः प्रभामिव विपासितः इमां तु शीलसम्पन्नां द्रष्टुमिच्छति राघवः रावणेन प्रमथितां प्रभामिव विपासितः अस्या नूनं पुनर्लाभाः अस्या नूनं पुनर्लाभाः राघव प्रीतिमेष्यति राघव प्रीतिमेष्यति अस्या नूनं पुनर्लाभाः अस्या नूनं पुनर्लाभाः राघव प्रीतिमेष्यति राघव प्रीतिमेष्यति राजा राज्यात् परिभ्रष्टः राजा राज्यात् परिभ्रष्टः पुनः प्राप्येव मेदिनीं पुनः प्राप्येव मेदिनीं राजा राज्यात् परिभ्रष्टः राजा राज्यात् परिभ्रष्टः पुनः प्राप्येव मेदिनीं पुनः प्राप्येव मेदिनीम् अस्या नूनं पुनर्लाभाः राघव प्रीतिमेष्यति राजा राज्यात् परिभ्रष्टः पुनः प्राप्येव मेदिनीम् कामभोगैः परित्यक्ता कामभोगैः परित्यक्ता हीना बन्धुजनेन च हीना बन्धुजनेन च कामभोगैः परित्यक्ता कामभोगैः परित्यक्ता हीना बन्धुजनेन च हीना बन्धुजनेन च धारयत्यात्मनो देहं धारयत्यात्मनो देहम् तत्समागमकाङ्क्षिणी तत्समागमकाङ्क्षिणी धारयत्यात्मनो देहं धारयत्यात्मनो देहम् तत्समागमकाङ्क्षिणी तत्समागमकाङ्क्षिणी कामभोगैः परित्यक्ता हीना बन्धुजनेन च धारयत्यात्मनो देहम् तत्समागमकाङ्क्षिणी नैषा पश्यति राक्षस्यो नैषा पश्यति राक्षस्यो नेमान् पुष्पफलद्रुमान् नेमान् पुष्पफलद्रुमान् नैषा पश्यति राक्षस्यो नैषा पश्यति राक्षस्यो नेमान् पुष्पफलद्रुमान् नेमान् पुष्पफलद्रुमान् एकस्थहृदया नूनम् एकस्थहृदया नूनम् राममेवानुपश्यति राममेवानुपश्यति एकस्थहृदया नूनम् एकस्थहृदया नूनम् राममेवानुपश्यति राममेवानुपश्यति नैषा पश्यति राक्षस्यो नेमान् पुष्पफलद्रुमान् एकस्थहृदया नूनम् राममेवानुपश्यति भर्ता नाम परं नार्या भर्ता नाम परं नार्या भूषणं भूषणादपि भूषणं भूषणादपि भर्ता नाम परं नार्या भर्ता नाम परं नार्या भूषणं भूषणादपि भूषणं भूषणादपि एषा विरहिता तेन एषा विरहिता तेन भूषणार्हा न शोभते
भूषणार्हा न शोभते एषा विरहिता तेन एषा विरहिता तेन भूषणार्हा न शोभते भूषणार्हा न शोभते भद्रा नाम परं नार्या भूषणं भूषणादपि एषा विरहिता तेन भूषणार्हा न शोभते दुष्करं कुरुते रामः दुष्करं कुरुते रामः हीनो यदनया प्रभुः हीनो यदनया प्रभुः दुष्करं कुरुते रामः दुष्करं कुरुते रामः हीनो यदनया प्रभुः हीनो यदनया प्रभुः धारयत्यात्मनो देहं धारयत्यात्मनो देहं न दुःखेनावसीदति न दुःखेनावसीदति धारयत्यात्मनो देहं धारयत्यात्मनो देहं न दुःखेनावसीदति न दुःखेनावसीदति दुष्करं कुरुते रामः हीनो यदनया प्रभुः धारयत्यात्मनो देहं न दुःखेनावसीदति इमाम् असितकेशान्ताम् इमाम् असितकेशान्ताम् शतपत्रनिभेक्षणाम् शतपत्रनिवेक्षणाम् इमाम् असितकेशान्ताम् इमाम् असितकेशान्ताम् शतपत्रनिभेक्षणाम् शतपत्रनिवेक्षणाम् सुखार्हाम् दुःखिताम् दृष्ट्वा सुखार्हाम् दुःखिताम् दृष्ट्वा ममापि व्यथितं मनः ममापि व्यथितं मनः सुखार्हाम् दुःखिताम् दृष्ट्वा सुखार्हाम् दुःखिताम् दृष्ट्वा ममापि व्यथितं मनः ममापि व्यथितं मनः इमाम् असितकेशान्ताम् शतपत्रनिवेक्षणाम् सुखार्हाम् दुःखिताम् दृष्ट्वा ममापि व्यथितं मनः क्षितिक्षमा पुष्करसन्निभाक्षी क्षितिक्षमा पुष्करसन्निभाक्षी या रक्षिता राघवलक्ष्मणाभ्याम् या रक्षिता राघवलक्ष्मणाभ्याम् क्षितिक्षमा पुष्करसन्निभाक्षी क्षितिक्षमा पुष्करसन्निभाक्षी या रक्षिता राघवलक्ष्मणाभ्याम् या रक्षिता राघवलक्ष्मणाभ्याम् सा राक्षसीभिर्विकृतेक्षणाभिः सा राक्षसीभिर्विकृते क्षणाभिः संरक्ष्यते सम्प्रति वृक्षमूले संरक्ष्यते सम्प्रति वृक्षमूले सा राक्षसाभिर्विकृतेक्षणाभिः सा राक्षसीभिर्विकृते क्षणाभिः संरक्ष्यते सम्प्रति वृक्षमूले संरक्ष्यते सम्प्रति वृक्षमूले क्षितिक्षमा पुष्करसन्निभाक्षी या रक्षिता राघवलक्ष्मणाभ्याम् सा राक्षसीभिर्विकृते क्षणाभिः संरक्ष्यते सम्प्रति वृक्षमूले हिमहतनलिनीव नष्टशोभा हिमहतनलिनीव नष्टशोभा व्यसनपरम्परयाति पीड्यमाना व्यसनपरम्परयाति पीड्यमाना हिमहतनलिनीव नष्टशोभा हिमहतनलिनीव नष्टशोभा व्यसनपरम्परयाति पीड्यमाना व्यसनपरम्परयाति पीड्यमाना सहचररहितेव चक्रवाकी सहचररहितेव चक्रवाकी जनकसुता कृपणां दशां प्रपन्ना जनकसुता कृपणां दशां प्रपन्ना सहचररहितेव चक्रवाकी सहचररहितेव चक्रवाकी जनकसुता कृपणां दशां प्रपन्ना जनकसुता कृपणां दशां प्रपन्ना हिमहतनलिनीव नष्टशोभा व्यसनपरम्परयाति पीड्यमाना सहचररहितेव चक्रवाकी जनकसुता कृपणां दशां प्रपन्ना अस्या हि पुष्पावनताग्रशाखाः अस्या हि पुष्पावनताग्रशाखाः शोकं दृढं वै जनयन्त्यशोकाः शोकं दृढं वै जनयन्त्यशोकाः अस्या हि पुष्पावनताग्रशाखाः अस्या हि पुष्पावनताग्रशाखाः शोकं दृढं वै जनयन्त्यशोकाः शोकं दृढं वै जनयन्त्यशोकाः हिमं व्यपायेन च शीतरश्मिः हिमव्यपायेन च शीतरश्मिः
अभ्युत्थितो नैकसहस्ररश्मिः अभ्युत्थितो नैकसहस्ररश्मिः हिमव्यपायेन च शीतरश्मिः किमव्यपायेन च शीतरश्मिः अभ्युत्थितो नैकसहस्ररश्मिः अभ्युत्थितो नैकसहस्ररश्मिः अस्या हि पुष्पावनताग्रशाखाः शोकं दृढं वै जनयन्त्यशोकाः किमव्यपायेन च शीतरश्मिः अभ्युत्थितो नैकसहस्ररश्मिः इत्येवमर्थ्यं कपिरन्ववेक्ष्य इत्येवमर्थं कविरन्ववेक्ष्य सीतेयमित्येव निविष्टबुद्धिः सीतेवमित्येव निविष्टबुद्धिः इत्येवमर्थं कपिरन्ववेक्ष्य इत्येवमर्थं कविरन्ववेक्ष्य सीतेयमित्येव निविष्टबुद्धिः सीतेयमित्येव निविष्टबुद्धिः संश्रित्य तस्मिन् निशसादवृक्षे संश्रित्य तस्मिन् निशसादवृक्षे बलिहरिणा ऋषभस्तरस्वी बलिहरिणा वृषभस्तरस्वी संश्रित्य तस्मिन् निशसादवृक्षे संश्रित्य तस्मिन् निशसादवृक्षे बलिहरिणा ऋषभस्तरस्वी बलिहरिणा वृषभस्तरस्वी इत्येवमर्थं कपिरन्ववेक्ष्य सीतेयमित्येव निविष्टबुद्धिः संश्रित्य तस्मिन् निशसादवृक्षे बलिहरिणा वृषभस्तरस्वी इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे हनुमत्परितापो नाम षोडशः सर्गः जानकीकान्तस्मरणम् जय जय राम राम